पानूकः पुष्पजाल विलसलीलालका मातृका कान्ताकञ्चदलेक्षणा कलिमलभ्रदं श्रेणी कलिकां काञ्चीं पुरगारदाम शुभाङ्गां काञ्चीपुरीनायिका कामाक्षी करिकुम्भसन्निभकुचां वन्दे महेशप्रियाम् काशाम्भाशुकौम्भासूरां प्रविलसत्कोशत्ये सन्निभां चन्द्रकर्णाललोचनां सुरुचिरुलङ्कारभूषज्वलाम् ब्रह्मश्रीपतिवासवादिमुनिभिः संसेवितां कामाक्षी गजराजमन्द गमना वन्दे महेशप्रिया ऐं क्लीं सुरोतीयां वदन्ती मुञ्जस्तात्तताररूपां परां वाचाम् आदिमकरणां हृदि सदा ध्यायन्ति यां योगिनः बालां फलविलोचनां नवस्पावर्णसूक्ष्मारश्रितां कामाक्षी कलितवातसंभवां वन्दे महेशप्रियाम् यत्पादम्बुजरेणुलेक्षाम् अनीशां लब्धा विदन्ते विदरविश्वां तत्पर्यन्तविष्णुरखिलं यस्य प्रसादचिरां रुद्रः सहरिति शृणतां तदखिलं यन्मायाय मोहिताः कामाक्षी अतिचित्रचारुचरितां वन्दे महेशप्रियाम् सूक्ष्मातसूक्ष्मतरां सुलक्षिततनुं श्रान्तशरीरलेक्षतां वीक्षाक्षितराक्षसत्रिभुवनेश्वरि अक्षयाम् साक्षात् रक्षणलक्षितशर्मैः दाक्षायणि साक्षिणि वा दाक्षायिणि साक्षिणि कामाक्षि शुभलक्षणे सुललितां वन्दे महेशप्रिया ओङ्कारणदीपिकाम् उपनिषत्प्रसादपरावतीम् अम्रया बुद्धिचन्द्रिका अधतां प्रथम स्वः सप्रभां काञ्चीपट्नपञ्चाक्षन्त्रशुकी कारुण्यकलोलिनी कामाक्षि शिवकामराज महिषीं वन्दे महेशप्रिया ह्रीङ्कारात्मकवर्णमात्रपठनादयन्त्रीं श्रियं तन्वतीः चिन्मन्त्रां भुवनेश्वरी अनुदिनं भिक्षप्रधानश्रमां विश्वागोगनिवारिणि विमलनि विश्वाम्बरमातृका कामाक्षि परिपूर्णचन्द्रवदनां वन्दे महेशप्रिया वाग्देवती च या वदन्ति मुन्यः क्षीरापि कन्येति च श्रोणीभृतनीयेति च श्रुतिगिरो याम् अमन्नति स्फुटीम् एकनेकफलप्रदां बहुविधकार सन्वतीं कामाक्षी सकलार्तिभजनप्रदां वन्दे महेशप्रिया मायामदिं करणां त्रिजगत् आराधिं दिव्यम्
आनन्दमृतवारिराशिनिलयां विद्यां विपक्षिदिव्यां मायामनुषरूपिणी मणिलसन्मद्यां महामातृकां कामाक्षी करिराजमदगमना वन्दे महेशप्रियाम् कान्ता कामुदगा करीन्द्रकमला कमरी वामगावारकामुदा कल्याणी कलितावात्र सुधाङ्गा कस्तूरिकार्चर्चिताम् कम्पतीरसालमुल निलयां कारुण्यकलोलिनी कल्याणानि करोतु मे भगवती काञ्चीपुरी देवता काञ्चीपुरी देवता काञ्चीपुरी देवता इति श्रीमद् आदिशङ्कराचार्य विरचित श्री कामाक्षि स्तोत्रम् सम्पूर्णम् कामाक्षि स्तोत्रम् सम्पूर्णम्।